ॐ गुरुभ्यो नमः श्रीमद्भगवद्गीता पदमूडव अध्यायं क्षेत्रक्षेत्रज्ञविभागयोगम् श्लोकमु यथा प्रकाशयत्येकः कृत्स्नं लोकमिमं रविः ఎలాగైతే ఒక్క సూర్యుడే సమస్త సౌర కుటుంబమును ప్రకాశింపజేయును అలాగే ఒక ఆత్మయే సమస్త ప్రాణుల ఎందు స్థితమై వాటిని చైతన్యవంతులుగా చేయుచున్నది त्येकः यथा प्रकाशयत्येकः यथा प्रकाशयत्येकः कृत्स्नम् कृत्स्नम् लोकमिमम् लोकमिमम् रविः रविः कृत्स्नम् लोकमिमं रविः कृत्स्नम् लोकमिमं रविः यथा प्रकाशयत्येकः कृत्स्नम् लोकमिमं रविः यथा प्रकाशयत्येकः कृत्स्नम् लोकमिमं रविः क्षेत्रम् क्षेत्रम् क्षेत्री क्षेत्री तथा तथा कृत्स्नम् कृत्स्नम् क्षेत्रम् क्षेत्री तथा कृत्स्नम् क्षेत्रम् क्षेत्री तथा कृत्स्नम् प्रकाशयति प्रकाशयति भारत भारत प्रकाशयति भारत प्रकाशयति भारत क्षेत्रं क्षेत्री तथा कृत्स्रम प्रकाशयति भारतं क्षेत्रं क्षेत्री तथा कृष्णं प्रकाशयति भारतं यथा यथा प्रकाशयत् एकह प्रकाशयत्येकः यथा प्रकाशयत्येकः यथा प्रकाशयत्येकः कृत्स्नं कृत्स्नं लोकमिमं लोकमिमम् रविः रविः कृत्स्नम् लोकमिमं रविः कृत्स्नम् लोकमिमं रविः यथा प्रकाशयत्येकः कृत्स्नम् लोकमिमं रविः यथा प्रकाशयत्येकः कृत्स्नम् लोकमिमं रविः क्षेत्रम् क्षेत्रम् क्षेत्री क्षेत्री तथा तथा कृत्स्नम् कृत्स्नम् क्षेत्रम् क्षेत्री तथा कृत्स्नम् क्षेत्रम् क्षेत्री तथा कृत्स्नम् प्रकाशयति प्रकाशयति भारत भारत प्रकाशयति भारत प्रकाशयति भारत क्षेत्रं क्षेत्री तथा कृत्स्नम् प्रकाशयति भारत क्षेत्रं क्षेत्री शे तथा कृत्स्नं यथा प्रकाशयत्येकः यथा प्रकाशयत्येकः कृत्स्नम् लोकमि मम रविः कृत्स्नम् लोकमि मम रविः क्षेत्रं क्षेत्री तथा कृत्स्नम् क्षेत्रं क्षेत्री तथा कृत्स्नम् प्रकाशयति भारत प्रकाशयति भारत यथा प्रकाशयत्येकः यथा प्रकाशयत्येकः कृत्स्नम् लोकमिमं रविः कृत्स्नम् लोकमिमं रविः क्षेत्रम् क्षेत्री तथा कृत्स्नम् क्षेत्रं क्षेत्री तथा कृत्स्नम् प्रकाशयति भारत प्रकाशयति भारत यथा प्रकाशयत्येकः कृत्स्नम् यथा प्रकाशयत्येकः कृत्स्नम् लोकमिमं रविः क्षेत्रम् क्षेत्री तथा कृत्स्नम् प्रकाशयति भारत क्षेत्रं क्षेत्री तथा कृत्स्नम् प्रकाशयति भारत यथा प्रकाशयत्येकः कृत्स्नम् लोकमिमम् रविः यथा प्रकाशयत्येकः कृत्स्नम् लोकमिमम् रविः क्षेत्रम् क्षेत्री तथा कृत्स्नम् प्रकाशयति भारत क्षेत्रं क्षेत्री तथा कृत्स्नम् प्रकाशयति भारत यथा प्रकाशयत्येकः कृत्स्नं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत यथा प्रकाशयत्येकः कृत्स्नं लोकमिमं रविः क्षेत्रं लो क्षेत्री तथा कृत्स्नम् यथा प्रकाशयत्येकः कृत्स्नम् लोकमिमं रविः क्षेत्रम् क्षेत्री तथा कृत्स्नम् यथा प्रकाशयत्येकः कृत्स्नम् लोकमिमम् रविः क्षेत्रम् क्षेत्री तथा कृत्स्नम् प्रकाशयति भारत यथा प्रकाशयत्येकः कृत्स्नम् लोकमिमम् रविः यथा प्रकाशयत्येकः कृत्स्नम् लोकमिमं रविः क्षेत्रम् क्षेत्री तथा कृत्स्नम् प्रकाशयति भारत क्षेत्रम् क्षेत्री तथा कृत्स्नम् प्रकाशयति भारत यथा प्रकाशयत्येकः कृत्स्नं लोकमिमं रविः यथा प्रकाशयत्येकः कृत्स्नं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्रं क्षेत्री तथा कृत्स्नम् प्रकाशयति भारत यथा प्रकाशयत्येकः कृत्स्नम् लोकमिमं रविः यथा प्रकाशयत्येकः कृत्स्नम् लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नम् प्रकाशयति भारत क्षेत्रम् क्षेत्री तथा कृत्स्नम् प्रकाशयति भारत यथा प्रकाशयत्येकः कृत्स्नम् लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत यथा प्रकाशयत्येकः कृत्स्नं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत यथा प्रकाशयत्येकः कृत्स्नं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत यथा प्रकाशयत्येकः कृत्स्नं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नम् प्रकाशयति भारत यथा प्रकाशयत्येकः कृत्स्नम् लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नम् प्रकाशयति भारत यथा प्रकाशयत्येकः कृत्स्नम् लोकमिमम् रविः क्षेत्रम् क्षेत्री तथा कृत्स्नम् प्रकाशयति भारत यथा प्रकाशयत्येकः कृत्स्नम् लोकमिमम् रविः क्षेत्रं क्षेत्री तथा कृत्स्नम् यथा प्रकाशयत्येकः कृत्स्नं लोगमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत यथा प्रकाशयत्येकः ये कृत्स्नम् लोकमिमम् रविः क्षेत्रम् क्षेत्री तथा कृत्स्नम् प्रकाशयति भारत सर्वम् श्रीकृष्णार्पणमस्तु